ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वति नमस्तुभ्यं भरते कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यम् श्रीशङ्कराचार्यमथास्य पद्मपादं च हस्तामलकं च शिष्यम् तं तोटकं वार्तिककारमन्यान् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयम् नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपारकरुणा सिन्धुं ज्ञानदं शान्तरूपिणम् श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। मौनो व्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वर्षिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। मौनव्याख्या प्रकटितपरब्रह्मतत्त्वं युवानम् वसिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपम् रूपम् स्वात्मा रामं मुदितवदनं दक्षिणामूर्तिमीडे। तविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां ज्ञानदातारमारा
त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षं नमामि। वटविटपि समीपे भूमिभागे निषण्णम् सकलमुनिजनानां यानदातारमारान् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवम् जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूले बद्धा शिष्या गुरुर्युवा गुरोस्तु मौनो व्याख्यानं शिष्यास्तु छिन्न संशयाः। चित्रं वटतरोर्मूले वृद्धा शिष्या गुरुर्युवा गुरोस्तु मौनं व्याख्यानं शिष्यास्तु छिन्न संशयाः। विधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। निधये सर्वविद्यानां भिषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्ताय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। विश्वं दर्पणदृश्यमाननगरी तुल्यन्निजान्तर्गतम् विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतम् पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया पश्यन्नात्मनि मायया बहिरिवोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः बीजस्यान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुनः या कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् माया कल्पितदेशकालकलना मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया मायावीव विजृम्भयत्यपि महायोगी वयस्वेच्छया
तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते यस्यैव स्फुरणं सदात्मकमसत्कल्पार्थकं भासते साक्षात्तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् साक्षात् तत्त्वमसीति वेदवचसा यो बोधयत्याश्रितान् यत्साक्षात्करणोद्भवेन्न पुनरावृत्तिर्भवाम्भोनिधौ यत्साक्षात्करणोद्भवेन पुनरावृत्तिर्भवाम्भो तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये नानाच्छिद्रघटोधरस्थितमहादीपप्रभाभास्वरम् नानाचिद्रघटोदरस्थितमहादीपप्रभाभास्वरम् यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते ज्ञानं यस्य तु चक्षुरादिकरणद्वारा बहिस्पन्दते जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये जानामीति तमेव भान्तमनुभात्येतत्समस्तं जगत् तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये देहं प्राणमपेन्द्रियाण्यपि चलां बुद्धिं च शून्यो विदुः देहं प्राणमपीन्द्रियाण्यपि तलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपमास्पदमिति कान्ताभृशं वादिनः मास्तु अहमिति भ्रान्ता भृशं वादिनः व्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये नमः इदं श्रीदक्षिणामूर्तये मायाशक्तिविलासकल्पितमहाव्योमो संहारिणे तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये कट्टतमतः श्लोकात् कक्षायाः ते रामः इदानीम् उत्तमश्लोकः दक्षिणामूर्तिस्तोत्रस्य प्रथमश्लोकद्वये आचार्यः समस्त वेदान्तसारम् उक्तवान्
शङ्कराचार्यः उक्तवन्तः ये श्लोकाः वर्तन्ते तृतीयतः ते व्याख्यानरूपे वर्तन्ते अतः एव उच्यते समस्तवेदान्तसारभूत श्लोकः इति प्रथमश्लोकः द्वितीयश्लोकः अपि अत्र प्रथमश्लोके आचार्यः दृष्टान्तद्वयम् उक्त्वा तेन आत्मानात्मनोः सम्बन्धः कीदृशः सम्बन्धः सत्यमिथ्या सम्बन्धः आत्मानात्मनोः सम्बन्धः सत्यमिथ्या सम्बन्धः आत्मा सत्यः अनात्मा मिथ्या तयोः सम्बन्धः कथं सम्भवति न सम्भवति यदि सम्बन्धः अस्ति तर्हि सः सम्बन्धः मिथ्या सम्बन्धः सत्य आत्मना सह केनापि अथवा कोऽपि सम्बन्धः केनापि भवितुं न अर्हति सत्यत्वात् मृद्घटयोः तत्र मृदा सह घटस्य कीदृशः सम्बन्धः तद्वत् मृत् सत्यं घटः मिथ्या घट अभावे अपि मृत् वर्तते एव यद्यपि घटः दृश्यते तथापि घटः नास्ति तत्तु मृत् एव सम्यक् विचारं कृत्वा द्रष्टुं शक्यते घटः कुत्र अस्ति घटः नास्ति मृदेव अस्ति नामरूपं दत्वा तत् मृत् घटः इति नाम्ना लोके ज्ञायते अतः मृत् एव अस्ति घट अभावे मृत् वर्तते मृत् अभावे घटस्य अभावः यथा मृत् सत्यः आत्मा मिथ्या तद्वत् मृत् सत्यः अनात्मा मिथ्या मृत् सत्यः घटः मिथ्या तद्वत् आत्मा सत्यः अनात्मा मिथ्या मिथ्या इति आत्मानात्मनोः सम्बन्धः दृष्टान्तद्वयेन अत्र उक्तमस्ति आचार्येण गतवर्गे अस्माभिः प्रथमदृष्टान्तं दृष्टम् किं तत् दर्पणे दृश्यमाननगरी तुल्यम् इदं विश्वम् दर्पणे दृश्यमाननगरी तुल्यम् इदं विश्वम् निजान्तर्गतं भवति निज आत्मनि सच्चिदानन्द आत्मनि ब्रह्मणि भवति एतत् प्रथमदृष्टान्तं दर्पणदृश्यमाननगरी तुल्यम् इदं विश्वम् इदं विश्वं यत् जगत् दृश्यते विश्वं दृश्यते अस्माभिः अनुभूयते तस्य स्वरूपं दृश्यमाननगरी तुल्यम् दृष्टान्तद्वारा आचार्यः तस्य मिथ्यात्वं प्रकटयति दर्पणनगरी दृष्टान्ते दर्पणः सत्यः दर्पणनगरी मिथ्या सा दर्पणदृश्यमाननगरी दर्पणात् पृथक्
भवितुं हर्गति वा न। दर्पणात् पृथक् न भवति। नगरी दर्पणनगरी दर्पणात् पृथक् न भवति। दर्पण अभावे दर्पणनगर्याः अभावः। दर्पणनगर्याम् अस्माभिः बहूनि वस्तूनि दृश्यन्ते। नगर्यां वस्तूनि वर्तन्ते, अतः एव दृश्यन्ते। तथापि दर्पणः एव तिष्ठति अत्र। दर्पणनगर्यां वासः सम्भवति वा न सम्भवति। व्यवहारः तदपि न सम्भवति। यद्यपि दर्पणनगर्या सह व्यवहारः न सम्भवति, दर्पणनगर्यां प्रवेशः अपि न सम्भवति, वासः न सम्भवति। दर्पणनगर्यां दृष्टं जलं पातुं न शक्यते। दर्पणनगर्याम् अग्निः अस्ति, अग्निः न दग्धः अपि न भवति। अतः दर्पणनगरी नास्ति इति वक्तुं शक्यते वा? दर्पणनगरी दृश्यते, तथापि व्यवहारः न सम्भवति। नगर्यया सह व्यवहारः न सम्भवति। अतः नगरी दर्पणनगरी अस्ति वा नास्ति वा? नास्ति इति वक्तुं शक्यते वा? नास्ति इति न अस्ति इति वक्तुं न शक्यते। दृश्यमानत्वात् दृश्यते, अस्माभिः दृश्यते, चक्षुर्भ्यां दृश्यते, अतः सत्यं। सत्यम् इति वक्तुं शक्यते वा? तदपि न बाधितत्वात्। दर्पण अभावे नगर्याः अभावः। अतः सत्यम् इति अपि न वक्तुं शक्यते। अतः दर्पणनगरी न सत् न असत्, सदसद्भ्याम् अनिर्वचनीयम्। तदेव मिथ्या इति। दृष्टान्ते दर्पणः सत्यः, दर्पणनगरी मिथ्या। यथा दृष्टान्ते दर्पणः सत्यः, दर्पणनगरी मिथ्या, तथा दार्ष्टान्ते अपि ब्रह्म सत्यं जगन्मिथ्या। ब्रह्म सत्यं भवति, जगत् मिथ्या भवति। एतत् अत्र अवश्यं स्मर्तव्यम्। किं तत्? अस्माभिः गतवर्गे पञ्चदशी कक्षायाम् अस्माभिः तत्र दृष्टान्तविषये किञ्चित् मुख्य अंशं दृष्टवन्तः। तद्भिन्नत्वे सति तद्गतभूयो धर्मवत्त्वं दृष्टान्तः। तत्र अस्माभिः विस्तारेण विचारः कृतः। तद्भिन्नत्वे सति तद्गतभूयो धर्मवत्त्वं दृष्टान्तः। अत्रापि अत्र दृष्टान्तः दर्पणदृश्यमाननगरी, काष्ठान्तः अस्ति। दर्पणदृश्यमाननगरी मिथ्या, दर्पणः सत्यः दृष्टान्तः। काष्ठान्तः आत्मा सत्यः, जगत् मिथ्या, अनात्मा मिथ्या। अतः तद्भिन्नत्वे सति भिन्नत्वम् अस्ति। आत्मनः सदृशः दर्पणः। यद्यपि
सदृशः इत्युक्ते तयोः ये धर्माः अस्ति साध्ये ये धर्माः सन्ति ते धर्माः दृष्टान्ते अपि भूयः भवेयुः भूयः सन्ति अतः सदृशः इत्युक्तं न तु आत्मा दर्पणः आत्मा दर्पणः वा न ये धर्माः दाष्टान्ते सन्ति ते धर्माः दृष्टान्ते अपि आत्मनः धर्माः क्वालिटीस् दर्पणे दर्पणे दृष्टान्ते दर्पणे बहुशः सन्ति तद्वत् अनात्मनः ये धर्माः ते दर्पणे नगर्यां बहुशः सन्ति सः एव दृष्टान्तः दृष्टान्तद्वारा दृष्टान्तस्य तत्त्वम् अवगन्तुं शक्यते दृष्टान्तः दाष्टान्तसदृशः न दर्पणसदृशः आत्मा इत्युक्ते न तु आत्मा दर्पणः केचित् धर्माः बहुशः दृष्टान्ते दृश्यन्ते अतः दृष्टान्तद्वारा दाष्टान्तस्य सम्यक् अवगमनम् दृष्टान्तः सः एव भवति सः दाष्टान्तात् भिन्नः किन्तु दाष्टान्तद्वारा यत् साध्यते तस्य धर्माः दृष्टान्ते विद्यन्ते अत्र दृश्यमाननगरी दृष्टान्तः दर्पणः दृष्टान्तः दाष्टान्तः आत्मा यथा दर्पणः दृष्टान्ते सत्यः तथा दाष्टान्ते आत्मा सत्यः दृष्टान्तनगरी यथा मिथ्या दृष्टान्ते दाष्टान्ते अनात्मा जगत् मिथ्या इति दृष्टान्तद्वारा आत्मानात्मनोः सत्यमिथ्या सम्बन्धः प्रकटीकृतम् अस्ति दर्पणदृश्यमाननगर्योः यथा सत्यमिथ्या सम्बन्धः अस्ति तद्वत् आत्मानात्मनोः अपि अधिष्ठान अध्यास सम्बन्धः सत्यमिथ्या सम्बन्धः अस्ति इदं विश्वं निजान्तर्गतं निज इत्युक्ते स्वस्मिन् आत्मनि अन्तर्गतं भवति निजान्तर्गतम् इदं विश्वम् आत्मनि ब्रह्मणि अन्तर्गतं भवति इत्युक्ते आत्मनः भिन्नत्वं नास्ति जगतः जगतः स्वातन्त्र्यं नास्ति स्वस्मिन् आत्मनि एव निजान्तर्गतम् इदं विश्वं निजान्तर्गतं भवति न तु बहिः आत्मनि एव इदं जगत् आत्मा एव किन्तु आत्मा न तु अनात्मा जगत् न भवति नामरूपात्मकं जगत् नामरूपे यदा सत्यात्मनः अव्यक्तं नामरूपाभ्यां भवति तत्र नामरूपाभ्यां यत् दृश्यते जगत्
नामरूपं वर्जयित्वा किम् अवशिष्यते जगति आत्मा एव। अतः नामरूपात्मा नामरूपा जगत् मिथ्या एव। अतः जगत् मिथ्या, मिथ्या सत्यः, किन्तु सत्य आत्मा न मिथ्या। एतत् सम्यक् ज्ञातव्यम्। सत्यमिथ्या सम्बन्धः इति यदा उक्तं, सत्य आत्मा सत्य आत्मा एव, कदापि मिथ्या न भवति। मिथ्या अनात्मा, मिथ्या सत्यः, किन्तु सत्यं न मिथ्या भवति। सत्य आत्मानं विना मिथ्या जगतः स्थितित्वं, मिथ्या जगतः अस्तित्वं न सम्भवति। अतः मिथ्या इति। मिथ्या इत्युक्ते न तु तुच्छः, सत्त्वा असत्त्वा इति वक्तुं न शक्यते, अतः एव अनिर्वचनीयम् इति दृष्टान्तद्वारा आचार्येण सत्यसम्बन्धः प्रतिपादितः आत्मानात्मनोः। द्वितीयदृष्टान्ते, द्वितीय उदाहरणमपि अत्र उक्तम्। द्वितीय उदाहरणमस्ति स्वप्नविश्वम्। स्वप्नविश्वं द्वितीय दृष्टान्तः। स्वप्न तत्तु वेदान्तशास्त्रे प्रसिद्धः दृष्टान्तः, स्वप्नप्रपञ्चः। प्रपञ्चः प्रपञ्चः एषः प्रपञ्चः अनात्मरूपप्रपञ्चः। जाग्रदवस्थायां यः प्रपञ्चः अनुभूयते अस्माभिः, अनात्मरूपप्रपञ्चः, स्वप्ने अपि अनुभूतं भवति। स्वप्ने अपि अनुभूतविश्वम् अस्ति। स्वप्ने अपि स्वप्नप्रपञ्चः अस्ति। जाग्रत् अवस्थायां प्रपञ्चः अनुभूयते, प्रपञ्चः अस्ति। तेन सह व्यवहारं कुर्वन्ति वयं, कुर्मः वयं, जनाः कुर्वन्ति व्यवहारं। स्वप्ने अपि प्रपञ्चः अस्ति, स्वप्नप्रपञ्चः, स्वप्ने अनुभूतं विश्वम् अस्ति। अत्र शङ्कराचार्याः वदन्ति, निद्रया उद्भूतं विश्वम् इव। निद्रा इति पदस्य अर्थः अज्ञानम् इति स्वीकर्तुं शक्यते। निद्रायाम् अज्ञानमेव अस्ति किल। निद्रया उद्भूतं, जागृतं, उद्भूतम् इत्युक्ते आविर्भूतं, प्रतीयमानं। निद्रया इति तृतीया विभक्ति हेतु। निद्रायाः कारणात्, निद्रावशात् यत् जगत् प्रतीयते, कुत्र? स्वप्नावस्थायां। तत् स्वप्नविश्वं, स्वप्नप्रपञ्चः। निद्रया उद्भूतम् इत्युक्ते उत्पन्नम्। उत्पूर्वक भूधातुः प्रत्ययं योजयित्वा उद्भूतम्, उत्पन्नम् इत्यर्थः। भासमानं, प्रतीयमानं, भासमानं। निद्राकारणेन, निद्रावशात्, निद्रायां यत् विश्वं प्रकटीभवति, तत् विश्वं स्वप्न पुरुषेण, स्वप्ने यः पुरुषः अस्ति तेन अथवा यत् विश्वं स्वप्न पुरुषः पश्यति, तत् निद्रायामेव भवति। निद्रायां विश्वं, स्वप्नविश्वं प्रकटीभवति, तत् स्वप्नविश्वम्। निद्राकारणेन आविर्भूतं जगत्।
इत्यर्थः स्वप्नजगत् स्वप्नविश्वम् उद्भूतम् उत्पन्नं निद्रया निद्रावशात् निद्रा कारणात् उद्भूतम् उत्पन्नं विश्वं स्वप्नविश्वं स्वप्नजगत् इव इव इति स्वप्ने किं भवति किं जायते स्वप्ने स्वप्नप्रपञ्चः कथं भवति किं जायते इति पृच्छेत् कथं जायते स्वप्नप्रपञ्चः अस्माकम् अन्तःकरणे मनसि जागृत अवस्थायां प्राप्त प्राप्तानां बहूनाम् अनुभवानां यानि वासनानि संस्काराः भवन्ति तानि वासनानि एव स्मृतयः स्मृतिरूपेण मनसि निहिताः सन्ति अस्माकं मनसि बहूनि वासनानि सन्ति कथं बहूनि वासनानि सम्भवन्ति जागृत अवस्थायां बहवः व्यवहारः क्रियन्ते तेन बहूनि वासनानि बहवः स्मृतयः मनसि निहिताः सन्ति मनसि आगताः ताः संस्काराः एव स्मृतयः एव सुषुप्ति अवस्थायां स्वप्नप्रपञ्चरूपेण आविर्भवति भवन्तः जागृत अवस्थायां सन्ति तत्र जागृत अवस्थायां संस्कारान् अवचिन्वन्ति संस्कारान् बहून् संस्कारान् तानेव स्वप्नप्रपञ्चे भवान् तस्य आविर्भवनं करोति शय्यां गत्वा यदा निद्रां कुर्वन्ति तत्र एव तस्मिन् क्षणे एव मनसि यानि वासनानि वर्तन्ते स्थितानि भवन्ति ते स्वप्नप्रपञ्चरूपेण प्रक्षिप्यन्ते सः एव स्वप्नप्रपञ्चः याः वासनाः वर्तन्ते जागृत अवस्थायां याः वासनाः अवच्छिन्वन्ति ता एव संस्काररूपेण वर्तन्ते ते एव सुषुप्त्यवस्थायां स्वप्नावस्थायां विश्वरूपेण तत्र स्वप्नसृष्टिरूपेण दृश्यते अतः स्वप्नप्रपञ्चः कः स्वप्नप्रपञ्चस्य सृष्टिकर्ता स्रष्टा भवानेव त्वमेव सृष्टिकर्ता स्वप्नप्रपञ्चस्य सृष्टिकर्ता स्रष्टा जागृत प्रपञ्चस्य सृष्टिकर्ता ईश्वरः तथा स्वप्नप्रपञ्चस्य सृष्टिकर्ता जीवः एव सः एव स्वप्नप्रपञ्चं सृजति अतः यदा वयं निद्रां कुर्मः तदा वासनाः एव स्वप्नसृष्टिरूपेण बहिः निर्गच्छन्ति अतः कः स्वप्नं सृजति अहमेव स्वप्नं सृजामि जीवः एव स्वप्नं सृजति जीवः एव स्वप्नप्रपञ्चस्य स्रष्टा भवति स्वप्ने स्वप्नजगत् जीवः सृजति अहं सृजामि स्वप्नजगत् स्वप्ने
तदर्थं किमपि वस्तु जागृत अवस्थायाः मया नीतं वा न। जागृत अवस्थायाः किमपि वस्तु मया स्वप्न जगति न नीतम्। सर्वं मया एव कृतम्। स्वप्नप्रपञ्चं कल्पितं, स्वप्नप्रपञ्चम् अहं कल्पयामि। जागृत अवस्थायां किमपि वस्तूनि मया नीतं, किन्तु स्वप्नप्रपञ्चं मया एव तत् कल्पितं। वस्तूनि, स्वप्नवस्तूनि, स्वप्ने यानि वस्तूनि सन्ति सर्वं मया एव कल्पितं, मया सृष्टम् इदं सर्वं स्वप्नजगत्। बृहदारण्यके उपनिषत् वदति, न तत्र रताः न रतयोगाः पन्थानः भवन्ति, अतः रथान् रतयोगान् पतः सृजते इति। स्वप्न विश्वे प्रपञ्चे स्वप्ने रथाः न सन्ति, रथमार्गाः अपि न सन्ति, तथापि वयं तत्र रथं मार्गं च वयं कल्पयितुं शक्नुमः। स्वप्ने रथे स्थित्वा प्रयाणमपि कर्तुं शक्नुमः। एतत् सर्वं स्वप्ने सम्भवति। अतः अहं स्वप्नप्रपञ्चस्य कर्ता, अहं स्वप्नप्रपञ्चं सृजामि, जीवः स्वप्नप्रपञ्चं सृजति। सृष्ट्वा किं भवति? तत् सृष्ट्वा तदेव तत्राविशत्। यथा तैत्तिरीयोपनिषदि उक्तम्, ईश्वरः इदं जगत् सृष्टवान्, सृष्ट्वा प्रविष्टवान्, तद्वत् अहमेव तस्मिन् स्वप्नप्रपञ्चे प्रविशामि। स्वप्नप्रपञ्चः मया सृष्टः, तस्मिन् प्रपञ्चे अहमेव प्रवेशनं करोमि, प्रवेशनं कृत्वा स्वप्नप्रपञ्चम् अनुभवामि। तस्य स्वप्नस्य अनुभवः कः करोति? अहमेव, जीवः एव स्वप्नं प्रविश्य स्वप्नप्रपञ्च प्रपञ्च अनुभवं, स्वप्नप्रपञ्चम् अनुभवामि। तत् सृष्ट्वा तदेव अनुप्राविशत् इति यथा उक्तं तद्वत् अत्रापि स्वप्नप्रपञ्च प्रपञ्चे अपि स्वप्नशरीरं सृष्ट्वा तत्र अहं प्रविश्य स्वप्नप्रपञ्चस्य अनुभवं करोमि, स्वप्नप्रपञ्चम् अनुभवामि। अतः अहमेव कर्ता, अहं सृजामि, अहमेव प्रविशामि स्वप्नप्रपञ्चे, अहमेव स्वप्नप्रपञ्चमपि अनुभवामि। एतत् सर्वं निद्रायां सम्भवति। निद्रायां या शक्तिः वर्तते, निद्राशक्ति तया सम्भवति। यथा जाग्रत् अवस्थायां मायाशक्त्या जगत् सृष्टिः सम्भवति, तद्वत् स्वप्न अवस्थायामपि शक्तिः अस्ति, निद्राशक्तिः। सा शक्तिः कुत्र अस्ति? मयि एव। यथा मायाशक्तिः ब्रह्मणि एव अस्ति, तद्वत् स्वप्ने या शक्तिः वर्तते, निद्राशक्तिः, तदपि मयि एव वर्तते। अतः निद्राशक्त्या प्रपञ्च सृष्टिः सम्भवति। यथा मायाशक्त्याः आवरणशक्तिः, विक्षेपकशक्तिः इति शक्तिद्वयमस्ति मायायाः। यथा मायायाः शक्तिद्वयमस्ति, तद्वत् निद्राशक्त्याः अपि। तत्र निद्राशक्त्याः एका शक्तिः अस्ति, विक्षेपशक्तिः। यया अहं किं करोमि?
अहं प्रपञ्चं सृजामि सृष्ट्वा प्रविशामि विक्षेप शक्त्या। अन्या शक्तिः अपि अस्ति। का का सा आवरणशक्तिः। यद्यपि अहमेव स्वप्नकर्ता स्वप्न प्रपञ्च कर्ता सृष्ट्वा प्रविशति अहमेव प्रविशामि तथा अपि या शक्तिः निद्राशक्त्या निद्राशक्त्याः विक्षेपशक्त्या यद्यपि अहं करोमि तथापि तत्र निद्राशक्त्याः अन्या शक्तिः अस्ति आवरणशक्तिः। तया किं भवति स्वप्ने प्रविष्टः अहम् एषः स्वप्नः इति विस्मरामि। स्वप्नप्रपञ्चस्य कर्ता अहमेव प्रविशामि प्रविश्य अहं विस्मरामि एषः स्वप्नः इति। स्वप्नावस्थायां मम एतत् ज्ञानं न अस्ति। एतत् सर्वं मया एव कल्पितं मया एव सृष्टम् इति ज्ञानं नास्ति। स्वप्नद्रष्टुः कृते स्वप्नावस्थायां स्वप्नः न भवति। द्रष्टा अस्ति स्वप्ने, किन्तु तस्य बुद्धिः नास्ति एषः स्वप्नः इति। तस्य कृते स्वप्नः सत्यः। यथा जागृत अवस्था तद्वत् स्वप्नावस्थायां स्वप्नः जागृत अवस्था इति तस्य सः मन्यते। स्वप्नद्रष्टा स्वप्नपुरुषः मन्यते। अतः स्वप्नद्रष्टुः कृते स्वप्नः न भवति। स्वप्नावस्थायां स्वप्नः इति न जानाति। स्वप्नः मिथ्या इति न जानाति। स्वप्नः सत्यः इति एव मन्यते स्वप्नद्रष्टा। कथम् एतत् सम्भवति? आवरणशक्त्या स्वप्नद्रष्टा स्वप्नमिति न जानाति। स्वप्नप्रपञ्चः सत्यमिव मन्यते। यदा सत्यं न ज्ञायते तत्र किं भवति? तत्र भ्रमाः एव भवन्ति एव, दोषाः एव भवन्ति। स्वप्नद्रष्टा चिन्तयति स्वप्न अवस्थायाम् अहं जाग्रत् पुरुषः इति। स्वप्न अवस्थायां स्वप्नपुरुषः मन्यते अहं जाग्रत् पुरुषः इति भ्रमः दोषः। स्वप्नदृष्टा न जानाति न कथयति कदापि अहं स्वप्न प्रपञ्चस्य कर्ता इति न वदति। अहं स्वप्नद्रष्टा अस्मि इति कदापि स्वप्नद्रष्टा न वदति। जाग्रत् पुरुषः इव स्वप्नविश्वम् अनुभवति। अतः अहं जागृतपुरुषः इति स्वप्नावस्थायां स्वप्नपुरुषः मन्यते। इति भ्रमः अस्ति तस्य। जाग्रत् प्रपञ्चस्य अनुभवं करोमि इति अपि सः मन्यते। स्वप्नपुरुषः स्वप्नावस्थायाम् अहं जागृत् पुरुषः अस्ति इति मन्यते। तत् प्रथमदोषः। द्वितीयः अस्ति अहं जागृत् प्रपञ्चस्य अनुभवं करोमि इति। यद्यपि प्रपञ्चः स्वप्नप्रपञ्चः तथापि सः तत्
न ज्ञात्वा जाग्रत् प्रपञ्चः इति अज्ञानेन मत्वा अहं जाग्रत् प्रपञ्चस्य अनुभवं करोमि इति मन्यते। एतत् सर्वम् आवरणशक्त्या एव सम्भवति, निद्रायाः शक्त्या एव सम्भवति। स्वप्नविश्वम् इति न ज्ञात्वा तस्मिन् स्थाने जाग्रत् विश्वं कल्पयति, चिन्तयति। अनन्तरं किं करोति? इदं विश्वं स्वप्न प्रपञ्चं मत्तः बहिः अस्ति, इत्युक्ते मत्तः भिन्नः अस्ति इति मन्यते। स्वप्नपुरुषः यथा जागृत् पुरुषः इदं विश्वम् इदं जगत् मत्तः भिन्नः इति मन्यते, तद्वत् स्वप्नपुरुषः स्वप्नावस्थायां स्वप्न प्रपञ्च विश्वं मत्तः बहिः भिन्नः इति मन्यते। अतः अतः एव स्वप्नावस्थायां यदा व्याघ्रः व्याघ्रः अस्माकं पृष्ठतः धावति स्वप्नावस्थायां, तर्हि किं किं कुर्मः वयमपि किं कुर्मः? वयमपि धावामः। व्याघ्रः मम पृष्ठतः धावति, तेन मम किं सम्भवति? मम भीतिः भवति, भीत्वा अहमपि धावामि। एतत् सर्वं स्वप्नावस्थायां सम्भवति। स्वप्नावस्थायां यः व्याघ्रः मया दृष्टं सः अपि मया एव सृष्टं, किन्तु अहं किं चिन्तयामि? स्वप्नव्याघ्रः मत्तः भिन्नः इति स्वप्नावस्थायाम् अहं मन्ये। अतः स्वप्नव्याघ्रतः अहं भीतः अस्मि। एतत् सर्वम् आवरणशक्त्यायाः कार्यमेव। अतः अहं जागृत् पुरुषः, जागृत् प्रपञ्चम् अनुभवामि। अहं जागृत् पुरुषः इति स्वप्नावस्थायाम् अहं मन्ये। अहं जागृत् यत् स्वप्नप्रपञ्चं तत् जागृत् प्रपञ्चम् इति मत्वा जागृत् प्रपञ्चम् अनुभवामि। तत् जागृत् तत् जागृत् विश्वं मत्तः भिन्नः अपि इति अहं मन्ये। एते सर्वे दोषाः, एते सर्वे भ्रमाः, एते सर्वे भ्रमाः। किन्तु अत्र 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 अन्यः विषयः, मुख्यविषयः अस्ति। ईश्वर अनुग्रहेण अथवा शास्त्रैः उक्तं स्वप्नप्रकारः तथा स्वप्न अवधिः कालः, स्वप्नः कालः च कर्मणा एव निर्धारितः भवति। स्वप्ने यत् कर्म अस्माभिः अनुभूयते तत्कर्म अस्माकं कृते अस्ति। तत्कर्म एव स्वप्नावस्थायाम् अस्माभिः अनुभूयते। तत्तु तात्कालिकरूपेण क्षीणं भवति, स्वल्प समये एव भवति। तत्कर्म कर्म अनुभवं कृत्वा अनन्तरं किं करोति? स्वप्नपुरुषः जागर्ति। स्वप्नपुरुषः जागर्ति, प्रबोधति। प्रबोधसमये किं भवति? तस्य एतेषां त्रयाणां दोषाणां परिष्कारः भवति।
प्रबोधे तस्य किं भवति? पूर्वम् अहं चिन्तितवान् अहं स्वप्नप्रपञ्चे अहं जाग्रत्पुरुषः मया एव अहं जाग्रत्पुरुषः जाग्रत्प्रपञ्चस्य अनुभवं करोमि जाग्रत्प्रपञ्चः मत्तः भिन्नः इति अहं पूर्वं मन्ये किन्तु उत्तिष्ट्वा प्रबोधे किं भवति मया स्वप्नः दृष्टः मया स्वप्नः दृष्टः इति यत् जगत् विश्वं मया अनुभूतं स्वप्नावस्थायां जागृतावस्थायां तत् न सत्यम् इति ज्ञानं भवति तदेव परिष्कारः अहं स्वप्नद्रष्टा आसम् न तु अस्मि अहं स्वप्नद्रष्टा पूर्वम् अहं स्वप्नद्रष्टा अतः जागृतावस्थायां मम एतत् ज्ञानं भवति स्वप्नजगत् जागृत अवस्थातः स्वप्नजगत् जागृत प्रपञ्चतः स्वप्नजगत् मिथ्या तस्य यद्यपि मम अनुभवः स्वप्नावस्थायां सत्यं किन्तु सत्य अनुभवः मया प्राप्तः स्वप्नावस्थायां अवस्थायाः कृते तत् यः अनुभवः पूर्वं प्राप्तः सः मिथ्या इति प्रबोधसमये स्वप्नात् उत्थाय सम्भवति अतः इदानीम् अत्र वदतु दृष्टान्तद्वारा स्वप्नजगत् जागृतजगत् इति जगत् द्वयम् अस्ति ताभ्याम् अथवा तयोः स्वप्नतयोः किं जगत् किं सत्यं का मिथ्या किं मिथ्या स्वप्नजगत् जागृत जगत् दृष्ट्या मिथ्या भवति जागृत पुरुषः सत्यः स्वप्न पुरुषः मिथ्या जागृत पुरुषः सत्यः स्वप्न पुरुषः मिथ्या जागृत प्रपंचः सत्यः स्वप्न प्रपंचः मिथ्या जागृत प्रपंच अनुभवः सत्यः स्वप्न प्रपंच अनुभवः मिथ्या स्वप्न प्रपंचस्य स्वातन्त्र्यं नास्ति यद्यपि स्वातन्त्र्यं नास्ति तथापि नास्ति इति न वक्तुं शक्यते स्वप्नावस्थायां मया एव स्वप्न प्रपंचस्य अनुभवः मया एव कृतः स्वप्न प्रपंचस्य अनुभवः मया एव कृतः स्वप्न प्रपंचे अतः नास्ति इति न वक्तुं शक्यते स्वप्नावस्थायां किन्तु यदा शय्यायाः अहम् उत्तिष्ठामि तदा एव मम ज्ञानं भवति स्वप्न प्रपंचः मिथ्या इति अतः स्वप्नप्रपंचः न असत् न सत् स्वप्नावस्थायाम् अनुभूयते जागृत अवस्थातः स्वप्न जगत् मिथ्या भवति इत्युक्ते असत् नास्ति इति अतः नास्ति इति न वक्तुं शक्यते अस्ति इति न वक्तुं शक्यते नास्ति इति न वक्तुं शक्यते अस्ति इति न जागृत पुरुषः अहं जागृत पुरुषः जागृत अवस्थायाम् अहं सत्यं स्वप्न प्रपंच मिथ्या
किन्तु स्वप्नपुरुषस्य कृते स्वप्नप्रपञ्चः सत्यं वा मिथ्या वा असत् वा सत् वा असत् इति न वक्तुं शक्यते। तस्य कृते स्वप्नप्रपञ्चः सत्यः एव तस्य कृते। अतः एव यदा व्याघ्रः पृष्ठतः धावति सः अपि धावति स्वप्नप्रपञ्चे। अतः असत् इति न वक्तुं शक्यते। सत् वा तदपि न वक्तुं शक्यते। जाग्रत अवस्थायां यदा जाग्रत् पुरुषः स्वप्न स्वप्नं यदा स्वप्न अनुभवं स्मरति तदा एव सः जानाति स्वप्नप्रपञ्चः मिथ्या इति न सत् इति। अतः स्वप्नप्रपञ्चः यथा स्वप्नप्रपञ्च तत् असत् इति स्वप्नप्रपञ्च स्वप्नप्रपञ्चे न सम्भवति असत् इति वक्तुं न शक्यते। तद्वत् एव इदं जगत् मिथ्या इति तदा वक्तुं शक्यते ज्ञान अवस्थायामेव। पारमार्थिकदृष्ट्या एव इदं जगत् मिथ्या। पारमार्थिक ज्ञानेन एव वक्तुं शक्यते इदं जगत् मिथ्या। अतः यथा स्वप्नजगत् मिथ्या जाग्रत् पुरुषस्य कृते जागत्पुरुषः सत्यं स्वप्नं प्रपञ्चः मिथ्या तद्वत् जागत्पुरुषः आत्मा सदृशः। दृष्टान्ते जागृत्पुरुषः आत्मसदृशः स्वप्नप्रपञ्चः अनात्मसदृशः। अतः आत्मा सत्यः अनात्मा मिथ्या। अहं जाग्रत् पुरुषः सत्यम् अस्मि स्वप्नप्रपञ्चः मिथ्या। अहं जाग्रत् पुरुषः जाग्रत् अवस्थायाम् अहं सत्यं स्वप्नप्रपञ्चः मम कृते मिथ्या। अतः स्वप्नविश्वस्य जाग्रत् पुरुषस्य च कः सम्बन्धः? स्वप्नविश्वं मिथ्या जाग्रत् पुरुषः सत्यः सत्यमिथ्या सम्बन्धः। तयोः सत्यमिथ्या सम्बन्धः अधिष्ठान अध्यास सम्बन्धः। यथा प्रथम उदाहरणे दर्पणे दृश्यमान नगरी तयोः सत्यमिथ्या सम्बन्धः प्रतिपादितः तद्वत् द्वितीय उदाहरणद्वारा अपि सत्यमिथ्या सम्बन्धः प्रतिपादितः। जाग्रत् पुरुषः स्वप्नश्च द्वितीय उदाहरणं। तत्र जाग्रत् पुरुषः आत्मसदृशः दृष्टान्ते दृष्टान्तः जाग्रत् पुरुषः दार्ष्टान्तः आत्मा दृष्टान्तः स्वप्नप्रपञ्चः दार्ष्टान्तः अनात्मा। अतः जाग्रत् पुरुष स्वप्नप्रपञ्चयोः यथा सत्यमिथ्या सम्बन्धः अस्ति तद्वत् आत्मानात्मनोः अपि सत्यमिथ्या सम्बन्धः इति उदाहरणद्वारा आचार्यः अत्र सत्यमिथ्यात्वतत्त्वं प्रकटयति। एवं न्यायं प्रयुज्य अस्माभिः वक्तुं शक्यते यत् अनात्मा दर्पणनगरी इव वर्तते अनात्मा स्वप्ननगरी इव अस्ति। प्रथम उदाहरणे उक्तवन्तः आचार्याः यत् आत्मा दर्पणसदृशः द्वितीय उदाहरणे आत्मा जाग्रत् पुरुष सदृशः इति। प्रथमदृष्टान्ते दर्पण प्रतिबिंबित नगरयोः मध्ये यः विलक्षणसम्बन्धः अस्ति सत्यमिथ्या सम्बन्धः विलक्षणसम्बन्धः इत्युक्ते सत्यमिथ्या सम्बन्धः। द्वितीयदृष्टान्ते अपि जाग्रत् पुरुष स्वप्नप्रपञ्चयोः मध्ये सः एव सम्बन्धः विलक्षणसम्बन्धः सत्यमिथ्या सम्बन्धः अस्ति इति उच्यते।
मिथ्यावस्तु मिथ्यावस्तु दर्पण नगरी प्रथम दृष्टान्ते, द्वितीय दृष्टान्ते स्वप्न प्रपंचः। सत्य वस्तु प्रथम दृष्टान्ते दर्पणः, द्वितीय दृष्टान्ते जागृत पुरुषः। मिथ्यावस्तु मिथ्यावस्तु कुत्र अस्ति? सत्यस्य अन्तः नास्ति, सत्यस्य बहिः अपि नास्ति। मिथ्यावस्तु सत्यस्य उदाहरणं दृष्टान्तं पश्यतु। दर्पणनगरी नगरी दर्पणे नास्ति, अन्तः नास्ति। दर्पणनगरी दर्पणे नास्ति, स्वप्न प्रपञ्चः जागृत पुरुषे नास्ति, बहिः अस्ति वा तदपि नास्ति। मिथ्यावस्तु सत्यात् भिन्नमपि न अस्ति, किन्तु मिथ्या वस्तु सत्यम् इव प्रतिभासते। मिथ्या वस्तु प्रतिभासते, सत्यस्य सत्तां स्वीकृत्य प्रतीयते, सः एव सत्यमिथ्या सम्बन्धः। सत्यवत् मिथ्या भासते। दर्पणनगरी सत्यवत् भासते, स्वप्न प्रपंचः सत्यवत् भासते, स्वप्न प्रपंचः। किन्तु दर्पणनगरी भवतु अथवा स्वप्न प्रपंचः द्वितीय उदाहरणे तत्तु दर्पणः अन्तः वा बहिः वा नास्ति। स्वप्न प्रपंचः जागृत पुरुषस्य अन्तः वा बहिः वा नास्ति। अतः एव मिथ्या इति। मिथ्या इत्युक्ते सत्यात् न भिन्नं। मिथ्या इत्युक्ते सत्यात् न भिन्नं, तस्य स्वातन्त्र्यं नास्ति। मिथ्यावस्तुनः स्वातन्त्र्यं नास्ति। सत्यवस्तुनः इत्युक्ते आत्मनः ब्रह्मणः सत्तां स्वीकृत्य एव सत्यवत् प्रतीयते, सः एव सम्बन्धः सत्यमिथ्या सम्बन्धः इति उदाहरणद्वयेन आचार्यः प्रकटीकृतवान्। द्वितीय उदाहरणं किमर्थं द्वितीय उदाहरणं दत्तम्? अतः एव दत्तं जागृत पुरुषः तथा स्वप्न प्रपंचः इति। जागृत पुरुष स्वप्न प्रपंचयोः मध्ये अपि सत्यमिथ्या सम्बन्धः वर्तते। स्वप्न प्रपंचः मिथ्या, जागृत पुरुषः सत्या। स्वप्न प्रपंच कथम् उत्पद्यते? जागृत पुरुषः मनसः एव स्वप्न प्रपंचं कल्पयति, सः एव जागृत पुरुषः इति मत्वा स्वप्न प्रपंचं प्रविशति, प्रविश्य सः एव स्वप्न प्रपंचस्य अनुभवं करोति। अतः यद्यपि वस्तुतः स्वप्नद्रष्टा अस्ति, स्वप्न प्रपंचं प्रविशति, स्वप्न प्रविश्य स्वप्न प्रपंचम् अनुभवति, तथापि क्रमेण अज्ञानेन जागृत पुरुषः इव मत्वा स्वप्ने बद्धः भवति। यथा स्वप्ने बद्धः भवति तथा अपि जागृत अवस्थायाम् अहम् आत्मा ब्रह्म इति न ज्ञात्वा जागृत अवस्था सत्यावस्था इति मत्वा जागृत अवस्थायां बद्धः भवति। यथा दृष्टान्ते जागृत पुरुषः सत्यं, स्वप्न प्रपंचः मिथ्या, तद्वत् दाष्टान्ते आत्मा सत्यः, इदं जगत् मिथ्या। एतत् उदाहरणद्वयं सम्यक् मनसि विधाय एव एतत् अवगन्तव्यम्। आत्मा सत्यः, जगत् मिथ्या। यत् जगत् अस्माभिः जागृत अवस्थायाम् अनुभूयते तस्य सत्यत्वं नास्ति, मिथ्या इति दृष्टान्तद्वारा
दृष्टान्तद्वारा सम्यक् प्रकटीकरोति आचार्यः। भवतु। इति बहिः मायया बहिः उद्भूतं यथा निद्रया निद्रावस्थायां निद्रावशात् इदं जगत् स्वप्नजगत् बहिः उद्भूतं स्वप्नप्रपञ्चं सृष्टवान् यदा निद्रायाः प्रबोधसमये अत्रापि प्रबोधः द्विप्रकारप्रबोधः अस्ति। प्रथमप्रबोधः स्वप्नावस्थातः जाग्रत् अवस्थायां प्रबोधनं, तत्तु प्रथमप्रबोधः। द्वितीयप्रबोधः जाग्रत् अवस्था अपि मिथ्या, ब्रह्म एव सत्यम् इति द्वितीयप्रबोधः कदा सम्भवति, कथं सम्भवति? द्वितीयप्रबोधः शास्त्रप्रमाणैः एव, आचार्य उपदेशेन शास्त्रप्रमाणैः एव सत्यप्रबोधः द्वितीयप्रबोधः सम्भवति। अतः उक्तं पश्यन् आत्मनि एव पश्यन्, मयि आत्मनि ब्रह्मणि एव इदं विश्वं पश्यन् इत्युक्ते आत्मनः भिन्नः जगत् नास्ति इत्युक्ते आत्मा सत्यः, इदं जगत् मिथ्या इति। पश्यन् आत्मनि पश्यन् आत्मनि मायया आत्मनि इदं निद्रया मायया बहिः यथा उद्भूतं स्वप्नप्रपञ्चः दर्पणदृश्यमाननगरी तुल्यम् इदं विश्वं निजान्तर्गतं स्वस्मिन् आत्मनि ब्रह्मणि एव निजान्तर्गतं पश्यन् आत्मनि यः पश्यति सः प्रबोधसमये साक्षात् कुरुते। प्रबोध इत्युक्ते प्रबोधः ज्ञानप्राप्तिः। प्रबोधसमये शास्त्रैः गुरुवाक्यैः यदा ज्ञानं भवति, ब्रह्मसत्यं जगन्मिथ्या इति सम्यक् ज्ञानम्, अप्रतिबद्धज्ञानं, सः एव प्रबोधसमये यः साक्षात् कुरुते स्वात्मानं आत्मानम् अद्वयम् इति। आत्मानम् अद्वयम्, आत्मा अद्वयः आत्मा अद्वयः आत्मानं प्रबोधसमये आत्मज्ञानं स्वात्मानम् अद्वयम् इति। प्रबोधसमये यः साक्षात् कुरुते, आत्मसाक्षात्कारं कुरुते, यः कुरुते सः अथवा तस्मै यः कुरुते आत्मसाक्षात्कारम् अज्ञानात् बहिः अथवा ज्ञानेन अज्ञान नाशनं भवति, तेन प्रबोधः भवति, ज्ञानं भवति, प्रबोधः। तत्समये यः प्रबोधसमये आत्मनः साक्षात्कारं यः कुरुते सः आत्मा ब्रह्म, अद्वयं ब्रह्म इति। स्वात्मानम् एव अद्वयम् इत्युक्ते आत्मा अद्वयम्, आत्मा अद्वयम्, अद्वैतम्।
अभेदः आत्मा इति। अभेदः आत्मा इत्युक्ते आत्मा एकः एव, इदं जगत् सर्वम् आत्मा एव, जीवः ईश्वरः जगत् सर्वम् आत्मा इति, अद्वयं ब्रह्म आत्मा इति। तत्र भेदबुद्धिः नष्टः भवति, नाशितः भवति गुरु उपदेशेन। अतः यः आत्मानम् अद्वयम् आत्मानं साक्षात् कुरुते क्रियापदस्य कर्म भवति स्वात्मानम् अद्वयम् प्रबोधसमये ज्ञानसमये तद्विधि प्रतिपातेन परिप्रश्नेन सेवया उपदेशन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। यथा यथा ज्ञानिभिः तथा गुरुणा प्राप्त उपदेशद्वारा ज्ञानं सम्भवति, तदा प्रबोधसमये यः आत्मानं अद्वयम् आत्मानं साक्षात् कुरुते, यस्य साक्षात्कारः भवति अहं ब्रह्म अस्मि इति, तस्मै सः एव दक्षिणामूर्तिः सः दक्षिणामूर्तेः न भिन्नः। अतः एव उक्तम् ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने इति। अतः तस्मै दक्षिणामूर्तये, सः एव दक्षिणामूर्तिः, यस्य ज्ञानम् अस्ति, यः ज्ञानं प्राप्तवान्, आत्मज्ञानं ब्रह्मज्ञानं प्राप्तवान्, सः दक्षिणामूर्तिः एव। अतः एव गुरुः दक्षिणामूर्तिः। गुरुः न तु शरीरमनसङ्गातः, यद्यपि सः व्यवहारे जागृत अवस्थासु सत्य शरीरमनसङ्गातः, तथापि सः दक्षिणामूर्तिः एव, तत्त्वरूपः एव। दक्षिणामूर्तिस् तत्त्वरूपः एव गुरुः। अतः तस्मै, सः एव गुरुः, दक्षिणामूर्तये ईश्वरः एव सः, तस्मै इदं दक्षिणामूर्तये मम नमस्कारः, इदं नमः इति ज्ञानिनः नमस्कारं करोति आचार्यः। यस्य ज्ञानम् अभवत् यस्य ज्ञानम् अस्ति तस्य मम नमस्कारः। सः दक्षिणामूर्तिनः न भिन्नः, तस्मै दक्षिणामूर्तिस्वरूपाय प्रबुद्धाय इदं नमः अहं नमस्कारं करोमि। श्रीगुरुमूर्तयः आदिगुरुः अस्ति, सः एव परम्परायां विद्यमानाः सर्वे गुरवः अपि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमम् अस्मदाचार्यपर्यन्तां सर्वे गुरवः दक्षिणामूर्तिस्वरूपिणः एव, प्रबुद्धाः एव। अतः सः ज्ञानी प्रबुद्धः साक्षात् दक्षिणामूर्तेः सकाशात् अभिन्नः। अतः तस्मै मम नमस्कारः, अहं नमस्कारं करोमि। अतः एव पुनः पुनः प्रत्येकं श्लोके आचार्येण उक्तमस्ति, तस्मै श्रीगुरुमूर्तये नमः इदं दक्षिणामूर्तये इति। तस्मै दक्षिणामूर्ति स्वरूपाय ज्ञानिने प्रबुद्धाय नमस्कारः इति प्रथम श्लोकस्य अर्थः। द्वितीयश्लोकात् पूर्वम् अत्र एका टीका वर्तते। मया उक्तं पूर्वं तत्त्वसुधा इति लघुटीका वर्तते। मानसोल्लासः अपि वर्तते, किन्तु मानसोल्लासः तत्र बहवः श्लोकाः सन्ति। तत्त्वबोध स्वयं प्रकाश यतीन्द्रेण विरचिता तत्त्वसुधा इति टीका वर्तते। तत्र श्लोकस्य अर्थः अस्ति, तदपि पश्यामः आगामिकक्षायाम्। अद्य कक्षां समापनं कुर्मः। द्वितीयश्लोकः अनन्तरं पश्यामः। एतत् व्याख्यानं पठित्वा अनन्तरं द्वितीय
श्लोकार्थस्य विचारं कुर्मः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। समिता मया उक्तं षष्ठतमश्लोकात् आरभ्य अन्ते पठामः इति, किन्तु समयः नास्ति। क्षम्यताम्। धन्यवादः। धन्यवादः। धन्यवादः जी। धन्यवादः शरण्जी।